अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः। द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रियश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तम् च माधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे रक्षश्च मे बलम् च महोजश्च मे सखश्च महायुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे पुरोगुंसि च मे शरीराणि च मे ज्येष्ठ्यम् च महाधिपत्यम् च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे देमा च मे महिमा च मे परिमा च मे प्रथिमा च मे भस्मा च मे द्राघुजा च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वसश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमानम् च मे सोक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथम् च मरुद्धम् च मरुद्धिश्च मे क्लुप्तम् च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शम् च मे मयश्च मे प्रियम् च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रम् च मे।